धिपत नम अथ गणपतथर्वशीर्षोपनिषत् ओं भद्रं कर्णे भी श्रृणुजा मेवा भद्रं पशे म्ष्त्र स्थिस्तुवासनूभि विशेव देवहितं यदायुः स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यम् अर्थं वच्मि सत्यं वच्मि अवत्वं त्वम् माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानवशिष्यम् अवपश्चात्तात् अव पुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वम् चिन्मजः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षम् ब्रह्मासि त्वं ज्ञानमयो ज्ञानमयोविज्ञानमयोऽसि सर्वं जगदिदन्ततो जायते सर्वं जगदिदन्तत्वस्तिष्ठति सर्वं जगदिदन्तव्यिलयमेष्यति सर्वं जगदिदन्तव्ये प्रत्येति त्वं भोमिरापो नलो निलो नभः त्वं चत्वारिवाक् पदानी त्वं गुणत्रयातेतह त्वं देहत्रयातेतह त्वं कालत्रयातेतह म् मूलाधारे स्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाञ योगिनो ध्याजन्ति नित्यम् त्वं ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रत्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्म भूर्भुवस्सुवरो गणादीम् पूर्वमुच्चार्यवर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचर्दात्री छंदीमगणपतिर्देता ओंगत नम एकंताय विमहे वक्रतुंडा धीमह तो दचोदया एकदंत चुर्हस्त पाशमकुशारिण रदम् च वरदम् हस्तैर्विभ्राणम् भूषिकध्वजम् रक्तम् लम्बोदरम् शोर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनन्देवम् जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यादौ प्रकृतेः पुरुषात्परम् एवंध्यां सोगी योगिनां वर ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तुंबोदरायदंताय विघ्र विनालानाशिने शिवसुताय श्रीवरदूर्त नमो नम भद्रंकर्णे भीश्रृणुजापदेवा भद्रं बश्ये भाग्य भरिया जत्रा हा स्थिरे रंगे स्तुष्टवागोंसा स्तनों भेहि व्यसे मदेवाहि ताययदा युहु स्वस्तेरा इंद्राव्रद्धश्रवा हा स्वस्तेरा पोषा विश्ववेदा ఓం ింతిశాంతి ఏ ఫలం శ్రీ గణపతి దేవతార్పణ వస్తు తత్సత్ ఈ వీడియో నచ్చితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి మీ విలువైన అభిప్రాయాన్ని కామెంట్ల ద్వారా తెలపండి